गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अव उत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वयि ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं तत्त्वो जायते, सर्वै जगदिदं तत्त्वस्तिष्ठति, सर्वै जगदिदं त्वयि लयमेष्यति, सर्वै जगदिदं त्वयि प्रत्ययति। त्वं भूमिरापो नलो निलो नभः, त्वयि चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वम् अवस्थत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः।